ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवतमहापुराणम् अष्टमस्कन्धः अथ 12 श्रीबादरायणिरुवाच। वृषध्वजो निशम्येधं योषिद्रूपेण दानवान् मोहयित्वा सुरगणान् हरिसोममपाययत्। वृषमारुह्य गिरिशः सर्वभूतगणैर्वृतः सह देव्याययौ द्रष्टुं यत्रास्ते मधुसूदनः। सभाजितो भगवता सादरं सोमया भवः सूपविष्ट उवाचेदं प्रतिपूज्य स्मयन् हरिम्। श्रीमहादेव उवाच। देवदेव जगद्व्यापिन् जगदीश जगन्मय सर्वेषामपि भावानां त्वमात्मा हेतुरीश्वरः। आद्यन्तावस्य यन्मध्यम् इदमन्यदहं बहिः यतो व्ययस्य नैतानि तत्सत्यं ब्रह्मचिद्भवान्। तवैव चरणाम्बोजं श्रेयस्कामानिराशिषः विसृज्यो भयतः सङ्गं मुनयः समुपासते। त्वं ब्रह्मपूर्णममृतं विगुणं विशोकम् आनन्दमात्रमविकारमनन्यधन्यत्। विश्वस्य हेतुर्उदयस्थितिसंयमानाम् आत्मेश्वरश्च तदपेक्षतयानपेक्षः। एकस्त्वं एव सदसद्वयमद्वयं च स्वर्णं कृताकृतमिवेह न वस्तुभेदः। अज्ञानतस्त्वयि जनैर्विहितो विकल्पो यस्माद् गुणैर्व्यतिकरो निरुपाधिकस्य। त्वां ब्रह्म केचिद्भावयन्त्युत धर्मम् एके परं सदसतोः पुरुषं परेशम् अन्ये वयन्ति नवशक्तियुतं परं त्वां केचिन्महापुरुषमव्ययमात्मतन्त्रम्। नागं परायुर्षयो न मरीचिमुख्या जानन्ति यद्विरचितं खलु सत्त्वसर्गाः। यन्मायया मुषितचेतस ईश दैत्य मर्त्याधयः किमुत शश्वतभद्रवृत्ताः। स त्वं समीहितमधस्थितिजन्मनाशं भूते हितं च जगतो भवबन्धमोक्षौ। वायुर्यथा विशति कं च चराचराख्यं सर्वं तदात्मकतयावगमो वरुन्सि। अवतारमया दृष्टा रममानस्य ते गुणैः सोऽहं तद्द्रष्टुमिच्छामि यत्ते योषिद्वपुर्धृतं। येन सम्मोहिता दैत्याः पायिताश्चामृतं सुराः तद्दिदृक्षव आयाताः परं कौतूहलं हिनः। श्रीशुक उवाच। एवमभ्यर्थितो विष्णुः भगवान् शूलपाणिना प्रहस्य भावगम्भीरं गिरिशं प्रत्यभाषत। श्रीभगवान् उवाच। कौतूहलाय दैत्यानां योषिद्वेषो मया कृतः पश्यतासुरकार्याणि गते पीयूषभाजने। तत्तेऽहं दर्शयिष्यामि दिदृक्षोः सुरसत्तम कामिनां बहुमन्तव्यं सङ्कल्पप्रभवोदयम्। श्रीशुक उवाच। इति ब्रुवाणो भगवान् तत्रैवान्तरधीयत सर्वतश्चारयश्चक्षुः भवास्ते सहो मयाम्। ततो ददर्शोपवने वरस्त्रियं विचित्रपुष्पारुणपल्लवद्रुमे विक्रीडतीं कन्दुकलीलया लसद्।
दुकूलपर्यस्तनितम्भमेखलाम् आवर्तनोद्वर्तनकम्पितस्तन प्रकृष्टहारोरुभारैर्पदे पदे प्रभज्यमानाम् इव मध्यतश्चलत् पथप्रवालं नयतीं ततस्ततः दिक्षु भ्रमत्कन्दुकचापलैर्भृशं ब्रोद्विग्नतारायतलोललोचनां स्वकर्णविप्राजितकुण्डलोल्लसत् कपोलनीलालकमण्डिताननां श्लथद्दुकूलं कभरिं च विच्युतां सन्नय्यतीं वामकरेण वल्गुना विनिघ्नतीमन्यकरेण कन्दुकं विमोहयन्तीं जगदात्ममायया तां वीक्ष्य देव इति कन्दुकलीलयेषद् व्रीडास्फुटस्मितविसृष्टकटाक्षमुष्टग स्त्रीप्रेक्षणप्रतिसमीक्षणविह्वलात्मा नात्मानमन्तिकवुमां स्वघनांश्च वेद तस्याः कराग्रात् स तु कन्दुको यदा गतो विधूरं तमनुव्रजस्त्रियाः वासस्य सूत्रं लघुमारुतो हरद् भवस्य देवस्य किलानुपश्यतः एवं तां रुचिरापाङ्घिं दर्शनीयां मनोरमां दृष्ट्वा तस्यां मनश्चक्रे विषज्जन्त्यां भवः किल तयापहृतविज्ञानः तत्कृतस्मरविह्वलः भवान्यापि पश्यन्त्या गतह्रीस्तत्पदं ययो सा तमायान्तमालोक्य विवस्त्रा व्रीडिता भृशं निलीयमाना वृक्षेषु हसन्तीनान्वतिष्ठत तामन्वगच्छद्भगवान् भवः प्रमुषितेन्द्रियः कामस्य च वशं नीतः करेणुम् इव यूतपः सोऽनुव्रज्यातिवेगेन गृहीत्वा निच्छतीं स्त्रियं केशबन्धमुपानीय बाहुभ्यां परिषस्वजे सोपगूढा भगवता करिणा करिणीयता इतस्ततः प्रसर्पन्ति विप्रकीर्णशिरोरुहा आत्मानं मोचयित्वाङ्घ सुरर्षभभुजान्तरात् प्राद्रवत्सा पृतुश्रोणी मायादेव विनिर्मितां तस्यासौ पदवीं रुद्रो विष्णोरद्भुतकर्मणः प्रत्यपद्यत कामेन वैरिणेव विनिर्जितः तस्यानुधावतो रेतः च स्कन्धामोघरेतसः शुष्मिनो यूतपस्येव वासितामनुधावतः यत्र यत्रापतन्मह्यां रेतस्तस्य महात्मनः तानि रूप्यस्य हेम्नश्च क्षेत्राण्यासन्महीपते सरित्सरस्सु शैलेषु वनेषु पवनेषु च यत्र क्वचासन् ऋषयः तत्र सन्निहितो हरः स्कन्ने रेतसि सोपश्यत् आत्मानं देवमायया जडीकृतं नृपश्रेष्ठ सन्न्यवर्तत कश्मलात् अथावगतमाहात्म्य आत्मनो जगदात्मनः अपरिज्ञेयवीर्यस्य न मेने तदुहाद्भुतं तमविक्लवमव्रीढम् आलक्ष्य मधुसूदनः उवाच परमप्रीतो बिभ्रत् स्वां पौरुषीं तनुम् श्री भगवानुवाच दिष्ट्या त्वं विबुधश्रेष्ठ स्वां निष्ठाम् आत्मना स्थितः यन्मे स्त्रीरूपया स्वैरं मोहितोऽप्यङ्गमायया को नु मेतितरेन्मायां विषक्तस्त्वद्धृते पुमान्
तांस्तान् विसृजतिं भावान् दुस्तरामकृतात्मभिः सेयं गुणमयी माया न त्वामभिभविष्यति मया समेता कालेन कालरूपेण भागशः। श्रीशुक उवाच एवं भगवता राजन् श्रीवत्साङ्केन सत्कृतः आमन्त्र्य तं परिक्रम्य सघनस्वालयं ययो आत्मांशभूतां तां मायां भवानीं भगवान् भवः शंसतां ऋषिमुख्यानां प्रीत्याचष्टाथ भारत अपि व्यपश्यस्त्वमजस्य मायां परस्य पुंसः परदेवतायाः अहं कलानां वृषभो विमुह्ये यया वशोऽन्ये किमुता स्वतन्त्राः इं मामपृच्छस्त्वमुपेत्य योगात् समासहस्रान्त उपारतं वै स एष साक्षात् पुरुषः पुराणो न यत्र कालो विशतेन वेदः। श्रीशुक उवाच इति ते विहितस्तात विक्रमशार्ङ्गधन्वनः सिन्धोर्निर्मतेन येन धृतः पृष्ठे महाचलः एतन्मुहुर्कीर्तयतोऽनुशृण्वतो नरिष्यते जातु समुद्यमः क्वचित् यदुत्तमश्लोकगुणानुवर्णनं समस्तसंसारपरिश्रमापहम् असधविषयमङ्घ्रिं भावगम्यं प्रपन्नान् अमृतममरवर्यानाशयत् सिन्धुमध्यं कपटयुवतिवेषो मोहयन् यः सुरारिन् तमहम् उपसृतानां कामपूरं नतोऽस्मि। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे शङ्करमोहनं नाम 12ोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।